ॐ नमो भगवते वासुदेवाय। अथाष्टादशोऽध्यायः। सूत उवाच। यो वै द्रौण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहाद्भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु तक्षकात् प्राणविप्लवात् न सम्मोहोरुभयाद् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं विज्ञाताजितसंस्थितिः वैयासकेर्जहौ शिष्यो गङ्गायां स्वं कलेवरं नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्यामाभिमन्यव एकराट् यस्मिन्नहनिर्ह्यैव भगवानुत्ससर्जगाम् तदैवेहानुवृत्तोऽसा वधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् सारंग इव सारभुक् कुशलान्यासु सिद्ध्यन्ते नेतराणि कृतानि यत् किन्नु बालेषु सूरेण कलिनाधीरभीरुना अप्रमत्तः प्रमत्तेषु यो वृको नृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव कथोपेतमाख्यानं यदपृच्छत यायाः कथा भगवतः कथनीयोरुकर्मणः गुणकर्माश्रयाः पुंभिः संसेव्यास्ता बुभुषुभिः ऋषय ऊचुः सूतजीवसमाः सौम्य शाश्वतीर्विशदं यशः यस्त्वं शंससि कृष्णस्य मर्त्यानाममृतं हि नः कर्मण्यस्मिन्ननाश्वासे धूमधूम्रात्मनां भवान् आपाययति गोविन्द पादपद्मासवं मधु तुलयामलवेनापि न स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः को नाम तृप्येद्रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानामगुणस्य जग्मुर्योगेश्वरा ये भवपाद्ममुख्याः तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् स वै महाभागवतः परीक्षित् येनापवर्गाख्यमदभ्रबुद्धिः ज्ञानेन वैयासकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलं तन्नः परं पुण्यमसंवृतार्थ माख्यानमत्यद्भुतयोगनिष्ठम् आख्याह्यनन्ताचरितोपपन्नं पारीक्षितं भागवताभिरामं सूत उवाच अहो वयं जन्मभृतोऽद्यः स्म वृद्धानुवृत्त्यापि विलोमजाताः दौष्कुल्यमादिं विधुनोति शीघ्रं
महत्तमानामभिधानयोगः कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वाद्यमनन्तमाहुः एतावतालङ्ननुसूचितेन गुणैरसाम्यानतिसायनस्य हित्वेतरान् प्रार्थयतो विभूतिर्यस्याङ्घ्रिरेणुञ्जुषते न भीप्सोः अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्हणाम्भः शेषं पुनात्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्रानुरक्ताः सहसैव धीरा व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्यमन्त्यं यस्मिन्न हिंसोपशमः स्वधर्मः अहं हि पृष्टोर्यमनो भवद्भिराचक्ष आत्मावगमोऽत्र यावान् नभः पतन्त्यात्मसमं पतत्रिणस्तथा समं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतः श्रान्तः क्षुधितस्त्रिषितो भृशं जलाशयमचक्षाणः प्रविवेश तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रियप्राणमनोबुद्धिमुपारतम् अस्थानत्रयात् परं प्राप्तं ब्रह्मभूतमविक्रियम् विप्रकीर्णजटाच्छन्नं रौरवेनाजिनेन च विशोष्यत्तालुरुदकं तथा भूतमयाचत अलब्धतृणभूम्यादिरसम्प्राप्तार्घ्यसूनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा क्षुत्रिभ्यामर्दितात्मनः ब्राह्मणं प्रत्यभूद्ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्मऋषेरंसे गताशु मुरगं विनिर्गच्छन् धनुष्कोट्या निधाय पुरसागमत् एष किन्निभृताशेष कर्णो मीलितेक्षणः मृषा समाधिराहोस्वेत् किन्नु स्यात् मृषा समाधिराहोस्वेत् किन्नु स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पीयूनां बलिभुजामिव स्वामिन्यघं यद्दासानां द्वारपानां सूनामिव ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्थः सभाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्त्रयुत्पथगामिनाम् तद्भिन्नसेतुनद्याहं सास्मि पश्यत मे बलम् इत्युक्त्वा रोषताम्राक्षो वयस्यान्दृशिबालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं तक्षकः सप्तमे हनि दङ्क्ष्यति स्म कुलाङ्गारं चोदितो मे ततद्रुहं ततोऽभ्येताश्रमं बालो
गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठो रुरोदः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य सनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगम् विसृज्य पुत्रं पप्रच्छ वत्स कस्माद्धीरोदिषि केन वा ते अपकृत मित्युक्तः स न्यवेदयत् निशम्य सप्तमतदर्हं नरेन्द्रं स ब्राह्मणो नात्मजमभ्यनन्दत् अहो बतान्हो महदज्ञते कृत मल्पीयसि द्रोह उरुर्दमोधृतः न वै नृभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विसहेन गुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अलक्ष्यमाने नरदेवनाम्नि रथाङ्गपाना वयमङ्गलोकः तदा हि चौरप्रचुरो विनङ्क्ष्य त्यरक्ष्यमाणो विवरूथवत्क्षणात् तदद्य नः पापमुपैत्यनन्वयं यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परं घ्नन्ति सपन्ति वृञ्जते पशून्स्त्रियोऽर्थान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां सुनां कपीनामिव वर्णशङ्करः धर्मपालो नरपतिः स तु सम्राट् बृहच्छ्रवाः साक्षान्महाभागवतो राजर्षिर्हयमेधयात् क्षुत्रिश्रमयुतो दीनो नैवास्मच्छापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः सप्ताः क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि हि इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः स्वस्ते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्भनं नामाष्टादशोत्सवः। श्रीकृष्णार्पणमस्तु।